न पद्मनी तटान्तदिव्यहर्मवासिने सुवर्णवाहन प्रियाय सूर्यकोटितेजसे अपर्णया विहारिणे पणाधरेन्द्रधारिणे सदा नमः शिवाय ते सदाशिवाय शम्भवे ततुङ्गभङ्गजः सुधांसुखण्डमूळये पतङ्गपङ्कजासु हृत्कृपीटयो निचक्षुषे भुजङ्गराजमण्डलाय पुण्यशालि बन्धवे सदा नमः शिवाय ते सदाशिवाय शम्भवे चतुर्मुखान नारविन्दवेदगीतभूतये चतुर्भुजानुजा शरीरशोभमानमूर्तये ताण्डवस्वरूपिणे सदा नमः शिवाय ते सदा शिवाय शम्भवे शरन्निशाकरप्रकाशमन्दहासमञ्जुला धरा प्रबाळभासमानवक्त्रमण्डलश्रिये रक्तविष्णुपालिने। सदा नमः शिवाय ते सदा शिवाय सहस्रपुण्डरीकपूजनैकशून्यदर्शना सहस्रनेत्रकल्पितार्य नाच्युताय भक्तिता सहस्र प्रकाशचक्रदायिने सदा नमः शिवाय ते सदा शिवाय शम्भवे रसरधाय रम्यपत्रभृध्रधाङ्गपाणये प्रसाधरेन्द्र चापसिञ्जिनीकृता नीलासिने स्वसारथीकृता जनुन्न वेदरूपवाजिने सदा नमः शिवाय ते सदा शिवाय शम्भवे अतिप्रगल्भवीरभद्रसिंहनादगर्जिता श्रुतिप्रभीतदक्षयागभोगिनाकसद्मनां गतिप्रदाय गर्जिताखिलप्रपञ्चसाक्षिणे सदा नमः शिवाय ते सदा शिवाय मृकण्डुसूनुरक्षणावधूतदण्डपाणयै सुगन्धमण्डलस्फुरत् प्रभाजितामृतां शभि अखण्डभोगसम्पदद्धलोकभावितात्मने सदा नमः शिवाय ते सदा शिवाय शम्भवे सदाशिवाय शम्भवे मधुरिपुविधिचक्रमुख्यदेवैरपि नियमाचितपापङ्कजाय कनगिरिशराशनाय तुभ्यं रजतसभापतये नमः शिवाय हालास्य नाथाय महेश्वराय हालाहलाङ्कृतकन्धराय मीनेक्षणाय पतये शिवाय नमो नमः सुन्दरताण्डवाय पतये शिवाय नमो नमः सुन्दरताण्डवाय सुवर्णपद्मनी तटान्तदिव्यधर्मवासिने सुवर्णवाहनप्रियाय सूर्यकोटितेजसे अपर्णया विहारिणे पणाधरेन्द्रधारिणे सदा नमः शिवाय ते सदाशिवाय शम्भवे स तुङ्गभङ्गजःजा सुधां सुखन्दमूलये पतङ्गपङ्कजासु हृत्कृपीटयोनिचक्षुषे भुजङ्गराजमण्डलाय पुण्यशालि सदा नमः शिवाय ते सदाशिवाय शम्भवे वेदगीतभूतये चतुर्भुजानुजा शरीरशोभमानमूर्तये ताण्डवस्वरूपिणे सदा नमः शिवाय ते सदा शिवाय शम्भवे शरन्निशाकरप्रकाशमन्दहासमञ्जुला धरप्रबालभासमानवक्त्रमण्डलश्रिये करस्फुरत्कपालमुक्तरक्तविष्णुपालिने सदा नमः शिवाय ते सदा शिवाय शम्भवे सहस्रपुण्डरीकपूजनैकशून्यदर्शना सहस्रनेत्रकल्पितार्य नाच्युताय भक्तिता प्रकाशचक्रदायिने सदा नमः शिवाय ते सदा शिवाय शम्भवे रसरधाय रम्यपत्रभृध्रधाङ्गपाणये रसाधरेन्द्र चापसिञ्जिनीकृता नीलासिने स्वसारथीकृता युन्नरूपवाजिने सदा नमः शिवाय ते सदा शिवाय शम्भवे अतिप्रगल्भवीरभद्रसिंहनादगर्जिता श्रुतिप्रभीतदक्षयागभोगिनाकसद्मना गतिप्रदाय गर्जिताखिलप्रपञ्चसाक्षिणे सदा नमः शिवाय ते सदा शिवाय मृकण्डुसूनुरक्षणावधूतदण्डपाणयी सुगन्धमण्डलस्फुरत् प्रभाजितामृतांशबे लोकभावितात्मने सदा नमः शिवाय ते सदा शिवाय शम्भवे सदाशिवाय शम्भवे मधुरिपुविधिचक्रमुख्यदेवैरपि नियमाचितपापङ्कजाय कनगिरिशराशनाय तुभ्यं रजतसभापतये नमः शिवाय हालास्य नाधाय महेश्वराय हालाहलाङ्कृतकन्धराय मीनेक्षणाय पतये शिवाय नमो नमः सुन्दरताण्डवाय मीने क्षणाय पतये शिवाय नमो नमः सुन्दरताण्डवाय सुवर्णपद्मनी तटान्तदिव्यहर्मवासिने सुवर्णवाहनप्रियाय सूर्यकोटितेजसे अपर्णया विहारिणे पणाधरेन्द्रधारिणे सदा नमः शिवाय ते सदाशिवाय शम्भवे स तुङ्गभङ्गजः कुजा सुधांसुखण्डमूळये पतङ्गपङ्कजासुहृत्कृपीटयोनिचक्षुषे भुजङ्गराजमण्डलाय पुण्यशालि बन्धवे सदा नमः शिवाय ते सदाशिवाय शम्भवे चतुर्मुखाननारविन्दवेदगीतभूतये चतुर्भुजानुजा शरीरशोभमानमूर्तये चतुर्विदार्थदानसौण्डताण्डवस्वरूपिणे सदा नमः शिवाय ते सदा शिवाय शम्भवे शरन्निशाकरप्रकाशमन्दहासमञ्जुला धरप्रबालभासमानवक्त्रमण्डलश्रिये करस्फुरत्कपालमुक्तरक्तविष्णुपालिने सदा नमः शिवाय ते सदा शिवाय शम्भवे सहस्रपुण्डरीकपूजनैकशून्यदर्शना सहस्रनेत्रकल्पितार्य नाच्युताय भक्तिता सहस्रभानुमण्डलप्रकाशचक्रदायिने सदा नमः शिवाय ते सदा शिवाय शम्भवे रसरधाय रम्यपत्र वृद्ध्रधाङ्गपाणये रसाधरेन्द्र चापसिञ्जिनी कृता नीलासिने वेदरूपवाजिने सदा नमः शिवाय ते सदा शिवाय शम्भवे अतिप्रगल्भवीरभद्रसिंहनादगर्जिता श्रुतिप्रभीतदक्षयागभोगिनाकसद्मनाम् गतिप्रदाय गर्जिताखिल प्रपञ्चसाक्षिणे सदा नमः शिवाय ते सदा शिवाय मृकण्डुसूनुरक्षणावधूतदण्डपाणयी सुगन्धमण्डलस्फुरत् प्रभाजितामृतां शभि अखण्डभोगसम्पदद्धलोकभावितात्मने सदा नमः शिवाय ते सदा शिवाय शम्भवे सदाशिवाय शम्भवे मधुरिपुविधिचक्रमुख्यदेवैरपि नियमाचितपापङ्कजाय कनगिरिशनाशनाय तुभ्यं रजतसभापतये नमः शिवाय हालास्य नाधाय महेश्वराय हालाहलाङ्कृतकन्धराय मीनेक्षणाय पतये शिवाय नमो नमः सुन्दरताण्डवाय मीने क्षणाय पतये शिवाय नमो नमः सुन्दरताण्डवाय सुवर्णपद्मनी तटान्तदिव्यशर्मवासिने सुवर्णवाहनप्रियाय सूर्यकोटितेजसे अपर्णया विहारिणे पणाधरेन्द्रधारिणे सदा नमः शिवाय ते सदा शिवाय शम्भवे स तुङ्गभङ्गजःजा सुधां सुखन्दमूलये पतङ्गपङ्कजासुहृत्कृपीटयोनिचक्षुषे भुजङ्गराजमण्डलाय पुण्यशालि सदा नमः शिवाय ते सदाशिवाय शम्भवे चतुर्मुखाननारविन्दवेदगीतभूतये चतुर्भुजानुजा शरीरशोभमानमूर्तये चतुर्विदार्थदानशौण्डताण्डवस्वरूपिणे सदा नमः शिवाय ते सदा शिवाय शम्भवे शरन्निशाकरप्रकाशमन्दहासमञ्जुला धरप्रबलभासमानवक्त्रमण्डलश्रिये करस्फुरत्कपालमुक्तरक्तविष्णुपालिने सदा नमः शिवाय ते सदा शिवाय शम्भवे सहस्रपुण्डरीकपूजनैकशून्यदर्शना सहस्रनेत्रकल्पितार्य नाच्युताय भक्तिता सहस्रभानुमण्डलप्रकाशचक्रदायिने सदा नमः शिवाय ते सदा शिवाय शम्भवे रसरधाय रम्यपत्र वृद्ध्रधाङ्गपाणये प्रसाधरेन्द्र चापसिञ्जिनीकृता कृता स्वसारथीकृता जनुन्नवेदरूपवाजिने सदा नमः शिवाय ते सदा शिवाय शम्भवे अतिप्रगल्भवीरभद्रसिंहनादगर्जिता श्रुतिप्रभीतदक्षयागभोगिनाकसद्मना गतिप्रदाय गर्जिताखिलप्रपञ्चसाक्षिणे सदा नमः शिवाय ते सदा शिवाय सिंभवे मृकण्डुसूनुरक्षणावधूतदण्डपाणयी सुगन्धमण्डलस्फुरत्प्रभाजितामृतां शबे अखण्डभोगसम्पदद्धलोकभावितात्मने सदा नमः शिवाय ते सदा शिवाय शम्भवे सदा शिवाय शम्भवे मधुरिपुविधिचक्रमुख्यदेवैरपि नियमाचितपापङ्कजाय कनगिरिशराशनाय तुभ्यं रजतसभापतये नमः शिवाय नाय महेश्वराय हालाहलाङ्कृतकन्धराय मीनेक्षणाय पतये शिवाय नमो नमः सुन्दरताण्डवाय मीने क्षणाय पतये शिवाय नमो नमः सुन्दरताण्डवाय इति श्रीहालास्य महात्मे पतञ्जलिकृत सदा शिवाष्टकं सम्पूर्णम्